क्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। हितनाम्नः अपत्यं हैतनामः हैतनामनः इति हितनाम्न इति वाच्यम् इति वार्तिकम् अस्माकं समाप्तं। तदनन्तरम् अग्रिमं सूत्रं ब्राह्मो जातौ इति अग्रिमं सूत्रम्। ब्राह्मः जातौ इति द्विपदं सूत्रम्। ब्राह्मः जातौ इति तत्र द्विपदं सूत्रम्। अपत्ये इति अनुवर्तते। अत्र आचार्येण पतञ्जलिना एतस्य सूत्रस्य योगविभागः कृतः अस्ति। ब्राह्मः इति एकः योगः, जातौ इति अपरः योगः। योगविभागो अत्र कर्तव्यः इति उक्तम्। तर्हि अर्थद्वयं भवति सूत्रस्य, इत्युक्ते भागद्वयम् अभूत्। सूत्रस्य योगविभागः, सूत्रविभागः क्रियते। ब्राह्मः इति एकं सूत्रम्, अनन्तरम् अपरं सूत्रम्, अपरं जातु इति अपरः भागः, अपरं सूत्रम् इति क्रियते। भाष्यकारस्य कल्पना अस्ति एषा। तर्हि ब्राह्मः जातौ, प्रथमः अंशः नाम ब्राह्मः इति। प्रथमे अंशे इनण्यनपत्ये इति सूत्रात् अनपत्ये इति अनुवर्तते। अनि इति च अनुवर्तते। एवं सूत्रस्य अर्थः भवति ब्रह्मन् इति शब्दात् अनपत्ये, अपत्यभिन्ने अर्थे अण्प्रत्यये परे टिलोपस्य निपातनं क्रियते। टिलोपस्य निपातनं भवति अत्र। एवम् अर्थः भवति। ब्राह्म इति निपात्यते इति। तत्र किं भवति? ब्राह्मः इति निपात्यते अनपत्ये अणि। ब्राह्मः इति निपात्यते कस्मिन् अर्थे? अपत्यभिन्ने अर्थे अण् प्रत्यये परे निपात्यते ब्राह्म इति। अर्थात् तत्र किं निपात्येत? तत्र टिलोपः निपात्यते। तत्र टिलोपः निपात्यते। तर्हि तस्य एकः भागः जातः। तस्य उदाहरणं पश्यामः। तस्य उदाहरणमस्ति ब्राह्मम् इति उदाहरणम्। अर्थात् प्रथमयोगस्य उदाहरणमस्ति ब्राह्मम् इति प्रथमयोगस्य उदाहरणम्। तत्र पश्यतु, ब्रह्मन् इति शब्दः। ब्रह्मन् इति शब्दे ब्रह्मन् इति शब्दः, ब्रह्मन् इति शब्दात् हविः इत्यर्थे, यदा ब्राह्मम् इत्युक्ते ब्राह्मं नाम हविः, हविर्विशेषः, ब्राह्मं नाम हविः। तर्हि हविः कस्य कामपि देवतामुद्दिश्य भवति। तर्हि अत्र किमस्ति? ब्रह्मा देवता अस्य इति ब्राह्मम्। ब्रह्मा देवता अस्य इति ब्राह्मम् इति। ब्राह्मं हविः, ब्राह्मं हविः अर्थात् यस्य हविषः देवता ब्रह्मा भवति तद् ब्राह्मं हविः। तर्हि ब्रह्मशब्दः, ब्रह्मन् शब्दात् अण् प्रत्ययः
अण् प्रत्ययः सा अस्य देवता इति सूत्रमस्ति। तत्सूत्रम् अग्रे वयं पठामः। सा अस्य देवता इति, सा अस्य देवता इति अण् प्रत्ययः। तर्हि ब्रह्मन् अण्, नकारस्य लोपः आदिवृद्धि ब्राह्मन्। इदानीं प्रथमः यः भागः ब्रह्मः इति योगः, ब्राह्मः इति योगेन अत्र टेः लोपः निपात्यते, ति लोपः निपात्यते। तर्हि किं भवति? ब्राह्म ब्राह्म अ ब्राह्म इति भवति। ब्राह्म अ ब्राह्म। अत्र टी लोपः अन्यत्र नास्ति, तत् केवलम् एकत्रैव भवति इति कृत्वा निपात्यते। तर्हि अत्र निपातितम् एतत्। तर्हि ब्राह्म अ ब्राह्मं हविः इत्यर्थः तत्र। पश्यतु, ब्राह्मः इति निपात्यते अनपत्ये अणि, ब्राह्मं हविः इति अस्ति। इति प्रथमसूत्रस्य ब्राह्मम् इति तत्र पुनः प्रातिपदिकं, तदनन्तरं पुनः सुप्रत्ययः नपुंसकलिङ्गे अमादेशः पूर्वरूपे एकादेशे ब्राह्मम् इति रूपं प्राप्नोति। तदनन्तरं द्वितीयं सूत्रं पुनः आयाति। तत्र योगविभागः पृथक् तु, तर्हि तस्य द्वितीयस्य भागस्य एवम् अर्थः भवति। योगविभागद्वितीय जातौ इति भवति। जातौ इति द्वितीयः भागः। जातौ इत्यत्र किं भवति? जातिवाच्ये जातिवाच्य अपत्यार्थस्य विवक्षायां किं भवति? अण् प्रत्यये परे तत्र जातिवाच्य अपत्यार्थे अस्ति, पूर्वमुक्तम् अनपत्ये अर्थे। अत्र किमस्ति? जातिवाच्य अपत्यार्थस्य विवक्षायाम् अण् प्रत्यये परे ब्रह्मन् शब्दात् टी लोपः न भवेत्। अपत्ये जातामणि ब्रह्मणः टी लोपः न स्यात् इति द्वितीयस्य योगस्य अर्थः। एवम् एकस्मिन्नेव सूत्रे योगविभागं कृत्वा सूत्रद्वयं कृत्वा कुत्रचित् एवं शब्दरूपसिद्ध्यर्थं महाभाष्यकारस्य प्रयत्नः एषः। तर्हि यौ ब्रह्म ब्रह्म ब्राह्म इति शब्दस्य एकः निपातितार्थः, निपात्यते इत्यर्थः। जातौ इत्यस्य किं भवति पुनः? ततः ब्रह्म इति सूत्रात् पृथगेव जातौ इति सूत्रं कर्तव्यम् इत्यर्थः। पश्यतु अत्र ब्राह्मं हविः ब्रह्मदेवता अस्ति इति विग्रहः, सा अस्य देवता इत्यन्न ततो जाताविधि। तथा ब्रह्म इति सूत्रात् पृथगेव जाताविधि सूत्रं कर्तव्यम् इत्यर्थः। पश्यतु, ततः ब्राह्म इति सूत्रात् पृथगेव जातो इति सूत्रं कर्तव्यम् इत्युक्ते सूत्रद्वयं। ब्राह्मः इति एकं सूत्रं, जातौ इति अपरं सूत्रम्। अत्र अस्मिन् सूत्रे जातौ इत्यत्र न म पूर्वो अपत्ये अवर्मणः इति पूर्वं यत् सूत्रं पठितमस्माभिः इति सूत्रात् अपत्ये इति न इति च अनुवर्तते। प्रकृत्या प्रकृत्यैकाचित्यतः प्रकृत्येति च ततः अपत्ये जातु। एतावत् अनुवृत्तिं कृत्वा किम् अनुवर्तते? नाम पूर्वो अपत्ये अवर्मणः इति सूत्रात् अपत्ये इति अनुवर्तते, न इति च अनुवर्तते। प्रकृत्यैकाच् इति सूत्रात् प्रकृत्या इत्यनुवर्तते। एवं मिलित्वा तदाह किमाह? यद् अपत्ये जातावणि ब्रह्मणः टिलोपो न स्यात्। अपत्ये जातावणि ब्रह्मणः टिलोपः न स्यात् इति सूत्रार्थः। ब्रह्मणः अपत्यम् इति अस्ति। ब्रह्मणः अपत्यं ब्राह्मणः, ब्रह्मणः अपत्यं ब्राह्मणः इति शब्दः। ब्रह्मन् इति शब्दः। ब्रह्मन् ब्रह्मन् शब्दात् किं भवति? ब्रह्मन् शब्दात् ब्रह्मणः सजातीयः पुत्रः, ब्रह्मणः सजातीयः पुत्रः इत्यर्थः। ब्रह्मणः सजातीयः पुत्रः भवति चेत् ब्रह्मणः अपत्यं ब्रह्मन् अण्
ब्रह्मणः सकाशात् सजातीयायां भार्यायाम् उत्पन्नः इत्यर्थः। किमस्ति? ब्रह्मणः सकाशात् सजातीयायां भार्यायाम् उत्पन्नः इत्यर्थः। योगविभागस्तु अयं भाष्ये स्पष्टः। अयं योगविभागः भाष्ये स्पष्टः इति अस्ति। योगविभागस्तु अयं भाष्ये स्पष्टः। तर्हि ब्रह्मन् आ आदिवृद्धि ब्राह्मण आ ब्राह्मण तत्र तेः अन् इति सूत्रेण टियोपस्य अभावः तत्र एतदुक्तं खलु टिलोपस्य अभावः भवति इति। सारी अन्येन सूत्रेण तत्र टिलोपाभावः तदनन्तरं पुनः टिलोपः अन्यदि सूत्रेण टिलोपः भवितुम् अर्हति तत्र तस्य अनेन निषेधः नै प्रकृत्यस्य न प्रकृत्यस्य टिलोपः नास्ति प्रकृत्यस्य रैट् अनेन प्रकृत्यस्य न स्तद्यते। सो अन् प्रकृत्या स्यात् तर्हि ब्राह्मण आ ब्राह्मण नकारस्य णत्वं ब्राह्मण एवं ब्राह्मणः सुप्रत्ययरूपे विसर्गे ब्राह्मणः। अत्र अपत्ये इति किम् इति प्रश्नः। अपत्ये इति शब्दः सूत्रे अस्ति अपत्ये अर्थे इति अर्थात् धातौ विभागे अपत्ये इति अस्ति। अत्र पश्यतु अपत्ये जातावणि ब्राह्मणः टिलोपो न स्यात् इति अपत्ये इति दृश्यते। अपत्ये इति किमर्थम्? अर्थात् अपत्यार्थे एव भवति वा? अपत्यार्थे एव भवति। अन्येषु अर्थेषु तथा न भवति। तत्र तु टिलोपः भवत्येव अन्येति भागस्य लोपः भवति। यदा उदाहरणं पश्यतु ब्राह्मी इति शब्दः ब्राह्मी ब्राह्मी इति कस्यचित् औषधविशेषस्य नाम। ब्राह्मी इति यदा बुद्धिवर्धक औषधमस्ति तत् ब्राह्मी ब्राह्मी इति तद् एवं चवनप्राश इव ब्राह्मी इत्यस्यापि प्राशादिकं भवति। तर्हि तत्र किं भवति कथं भवति रूपं? तत्र पश्यतु तत्र ब्राह्मी इति एक औषधिविशेषः तत्र तु एतत् नास्ति। किं नास्ति? ब्राह्मणः इयम् इत्यर्थे तत्र किं भवति? न तद्धिरे इति सूत्रेण टिलोपः भवति। ब्रह्मन् अ ब्रह्म ब्राह्म ब्राह्मी इति भवति। स्त्रीतो विवक्षायां ठिठाणन् इति सूत्रेण तत्र नीप अनन्तरं ब्राह्मी इति औषधविशेषः इति रूपं भवति। तत्र तत्र एतत् नास्ति टिलोपः नास्ति। तत्र टिलोपः नास्ति इत्यर्थः। ब्राह्मी औषधिः इति अर्थः। अग्रे गच्छामः। अग्रिमं सूत्रमस्ति औक्षमनपत्ये इति सूत्रम्। औक्षमनपत्ये इति औक्षमनपत्ये औक्षम् अनपत्ये इति द्विपदं सूत्रम्। औक्षम् अनपत्ये टिलोपस्य निपातनं क्रियते अनेन सूत्रेण। टिलोपस्य निपातनं क्रियते। तदेव अणि टिलोपो निपात्यते इति दृश्यते। अणि टिलोपो निपात्यते अण् प्रत्यये परे टिलोपः निपात्यते। अन्य सर्वे अनुवृत्ति तु पूर्वमेव उक्तं तदेव भवति अत्रापि। तर्हि अत्र किं भवति? अनपत्ये इति उक्तम्। अपत्यभिन्ने अर्थे इति अनपत्ये इति अर्थात्
जानामि एतत् कियत् तर्हि रैट् अपत्यभिन्ने अर्थे किं भवति अण अणि अणिपरे टिलोपः निपात्यते इति उक्तम् तर्हि टिलोपः निपात्यते तत्र औक्षं पदम् इति अस्ति औक्षं पदम् इति उदाहरणं तत्र औक्षं पदम् रैट् तर्हि तत्र पश्यतु औक्षम् इति औक्षं पदम् औक्षं नाम किमस्ति यदा औक्षस्य औक्षः नाम उक्षः उक्षः नाम किं वृषभः उक्षः वृषभः वृषभस्य पदं पदचिह्नं पादचिह्नं तद् औक्षम् इति अस्ति औक्षम् इति नाम पदं वृषभस्य पदचिह्नम् इत्यर्थः तर्हि उक्ष्णः इदम् इति तत्र उक्ष्णः इदम् इति तत्र विग्रहः उक्ष्णः इदम् ततः तत्र एवं भवति उक्षन् इति शब्दः उक्षन् इति शब्दः उक्षन् इति शब्दात् अण् प्रत्ययः तस्य इदम् इति सूत्रमस्ति तस्य इदम् इति सूत्रेण अण् प्रत्ययः तस्य इदं सर्वं सूत्रम् अग्रे वयं पठामः तस्य इदम् इति सूत्रेण अण् प्रत्ययः तर्हि उक्षन् आदिवृद्धि तत्र अण् इति पदचिह्नं दर्शयति अण् इति पदचिह्नार्थी तस्य इदम् इति तर्हि उक्ष आ टिलोप अनेन सूत्रेण टिलोपः निपात्यते तर्हि उक्ष आ आदिवृद्धि औक्ष आ औक्ष आदिवृद्धि औक्ष आ औक्ष आदिवृद्धि अनन्तरं विभक्तिकार्ये प्रातिपदिकसंज्ञा सुप्रत्ययामादेशे औक्षम् इति रूपं प्राप्नोति औक्षम् अग्रिमं तर्हि तत्र पुनः प्रश्नः अनपत्ये इति किम् अर्थात् तत्र अनपत्ये इति किमर्थम् इति तर्हि तत्र भिन्नः औक्ष उक्ष्णः अपत्यम् औक्ष्णः इति अस्ति उक्ष्णः उक्ष्णो अपत्यम् औक्ष्णः इति तत्र भिन्नं रूपम् अस्ति तत्र किं नास्ति तत्र तत्र टिलोपः नास्ति उक्षन् अण् औक्षन् अण् तत्र किं भवति एतस्य अल्लोपो अनः इति एतद् भवति न उक्ष्णः अपत्यम् औक्षन् अल्लोपो अनः इति सूत्रेण अकारस्य लोपः भवति अल्लोपो अनः इति अकारस्य लोपो भूत्वा किं भवति औक्ष्णः इति रूपं भवति तद् भिन्नं भवति औक्ष्णः इत्युक्ते उक्ष्णस्य अपत्यम् इति भवति तत्र पश्यतु अणः टिलोपः अपत्ये अणि टिलोपाभावे अल्लोपः इति भावः औक्षम् इति अपत्ये अपत्यार्थे तु किं भवति टिलोपाभावे अल्लोपः इति भावः पुनः अग्रिमं सूत्रं तत्र वस्तुतः इतोपि अस्ति तत्र एकनिमेषः तत्र सूत्रमस्ति तस्य कृते इदानीं पश्यामः वयं तद् अग्रिमं सूत्रमस्ति अल्लोपनः न भवति तत्र अल्लोपनः न भवति तत्र अग्रिमं सूत्रमस्ति तस्य कृते भिन्नम् अल्लोपनस्य तत्र निमित्तं न चलति तत्र शपूर्वहन् धृतराज्ञामणि इति सूत्रमस्ति पश्यतु शपूर्वहन् धृतराजः इति धृतराज्ञाम् अणि धृतराज शब्दः शपूर्वहन् धृतराज्ञाम् अणि शपूर्वहन् धृतराज्ञाम् अणि शपूर्वः यो हन् यो अन् तस्य हनादेश्च पुनः हनादेश्च इत्युक्ते किं हन् धातोः प्रयोगे पुनः धृतराजः इति तत्रापि भस्य भसप्ञकस्य अतः अकारस्य ह्रस्व अकारस्य लोपः अणि अण् प्रत्यये परे तर्हि सूत्रार्थे किम् अस्ति शपूर्वः यः अन् अर्थात् यः अन् भवति सः शपूर्वः भवति चेत्
किं भवति शपूर्वः यः अन्तस्य पुनः द्वितीयं किमस्ति हनादेश्च किं भवति शपूर्व अन्नन्तस्य पुनः हन् एवं धृतराजन् इति शब्दस्य च किं भवति अङ्गस्य अनः किं अकारस्य लोपः भवति इत्यर्थः हन् इत्यस्यापि अकारस्य लोपः भवति अनन्तरं पुनः धृतराजशब्दस्यापि अन्तिम अन् इत्यस्य अकारस्य लोपः भवति अर्थात् शपूर्वस्य अनः अकारस्य लोपः हन् इत्यस्य हकारस्य अन् इत्यस्य अकारस्य लोपः पुनः धृतराज इत्यस्यापि इत्यस्य लोपः भवति तर्हि तत्र एतत् सर्वं किं कस्मिन् अर्थे तत्र तत्र अण् प्रत्यये परे निमित्तं नाम अण् प्रत्यये परे इत्यर्थः अपत्यार्थे भवति शपूर्वः यो अन् तस्य पुनः हनादेश्च भस्य आतः अतः लोपः अणि इति भवति तर्हि तत्र पश्यामः तत्रैव औक्ष्णः इति भवति औक्ष्णः इति मया इदानीम् उक्तम् उक्षणः अपत्यम् उक्षण तस्य अपत्यम् इत्यर्थे औक्ष्णः इति भवति औक्ष्णः तत्र उक्षन् इति शब्दः तत्र किमर्थम् इत्युक्ते अत्र सर्वत्र अन् इति सूत्रेण प्रकृतिभावः भूयते प्रकृतिभावः भवति इति कृत्वा अल्लोपो अनः इति सूत्रस्य प्रवृत्ति अत्र भवितुं नार्हति तस्य सूत्रस्य प्रवृत्ति न भवति अल्लोपो अनः 64134 अनन्तरं परसूत्रमस्ति तत्र 167 अन् तेन कारणेन किं भवति अन् इति सूत्रेण प्रकृतिभावः तत्र भवति कारणम् अल्लोपो अनः इति सूत्रम् अपेक्षया कस्य सूत्रस्य परत्वमस्ति अन् इति सूत्रस्य परत्वमस्ति तद् 64167 अस्ति अन् अल्लोपो अनः इति सूत्रमस्ति 64134 अस्ति तर्हि अल्लोपो अनः इति सूत्रम् अपेक्षया अन् इति सूत्रं परसूत्रम् अस्ति इति कृत्वा तत्र किं न भवति तत्र प्रकृतिभावः विधीयते अन् इति सूत्रेण प्रकृतिभावः विधीयते चेत् अल्लोपो अनः इति सूत्रस्य पुनः तत्र प्राप्तिः न भवति तेन कारणेन अस्य सूत्रस्य विधानं चरितार्थम् अन्यथा अल्लोपो अनः इति सूत्रेण एव भवितुमर्हति स्म तर्हि एतस्य सूत्रस्य चरितार्थता का कारणम् अत्र अनः अकारलोपविधानार्थम् अल्लोपो अनः इति सूत्रं तु अस्ति एव खलु तर्हि अस्य सूत्रस्य पुनः अर्थात् तत्तु गतार्थत्वम् अस्ति वा तर्हि गतार्थः अस्ति वा एषः इति अस्य चरितार्थता का इति प्रश्नः तर्हि तस्य उत्तरमस्ति एतत् अन् इति सूत्रेण प्रकृतिभावः विधीयते तेन कारणेन अल्लोपो अनः इति सूत्रं तस्य पूर्वसूत्रमस्ति इति कृत्वा तस्य प्रवृत्तिः अत्र भवितुं नार्हति तेन किं भवेत् अत्र विशेषतया सूत्रस्य अपेक्षा अस्ति तेन इदं सूत्रं चरितार्थम् इति औक्ष्णः इति रूपम् एवम् अपरमपि एकम् उदाहरणं तक्ष्णः अपत्यं तक्षन् इति शब्दः तक्षः इत्युक्ते कः तक्षः इत्युक्ते यः किं वदति कार्पेण्टर् तक्षः कार्पेण्टर् यः काष्ठेषु कार्यं करोति सः तक्षः तक्षस्य अपत्यं तक्षणः अपत्यं तक्षन् इति शब्दः नकारान्तशब्दः तक्षणः अपत्यम् इति तत्रापि एवमस्ति शपूर्वत्वमस्ति तक्षन् इति अस्ति श पूर्वे अस्ति तक्षन् तर्हि शपूर्वत्वमस्ति इति कृत्वा अनः अकारस्य लोपः तर्हि तत्र किं भवति तक्ष्ण तक्ष्ण आदिवृत्ति ताक्ष्ण एकवारं पश्यतु पुनः तक्षन् अण्
नकारस्य इत्संज्ञालोपः तक्षण आ आदिवृद्धि ताक्षण आ अनेन सूत्रेण किं भवति शपूर्वहनधृतराज्ञाम् अणि इति सूत्रेण अत्र अनः अकारस्य लोपः तर्हि अनः अकारस्य लोपे तत्र किं भवति ताक्ष न ताक्ष्ण इति भवति मध्ये यः अकारः भवति सः लुप्तः भवति ताक्ष्ण ताक्ष्ण नकारस्य नत्वे ताक्ष्ण प्रथम एकवचने सुप्रत्यये रुत्वे विसर्गे ताक्ष्णः इति रूपं भवति ताक्ष्णः तत्र हन् धातोः विषये हन् विषये उदाहरणं ददाति हन् विषये तत्र वदति किं तत्र तत्र कश्चन शब्दः अस्ति किं यः भ्रूणहत्यां करोति तस्य अपत्यम् इति भ्रूणमस्ति तत्र अच्छा अत्र किमपि दत्तमस्ति अस्तु यः भ्रूणहन्ता भवति भ्रूणहन्तुः अपत्यम् इत्यर्थे तत्र भ्रूणशब्दः हन् धातु भ्रूण हन् इति हन् धातु क्युप् प्रत्ययः भ्रूण शब्दः हन् धातु क्युप् प्रत्ययः ब्रह्म भ्रूण वृत्रेषु क्युप् इति सूत्रमस्ति ब्रह्म भ्रूण वृत्रेषु क्युप् इति क्युप् प्रत्ययः इति भ्रूणहन् इति शब्दः भवति भ्रूणहन् इति शब्दः भवति एव किप् प्रत्ययः सर्वलोपी भवति भ्रूणहन् भ्रूणहन् इति शब्दात् किं भवति अण् प्रत्ययः तस्यापत्यम् इत्यर्थे इत्युक्ते भ्रूणहन्तुः अपत्यं भ्रूणहन् प्लस अण् भ्रूणहन् प्लस अण् भ्रूणहन् प्लस अण् नकारस्य लोपः नकारस्य लोपः भवति चेत् भ्रूणहन् आदिवृद्धि भ्रूणहन् अ इदानीं किं भवति तत्र हकारः अस्ति खलु तत्र हन् धातोः हकारस्य नित् प्रत्यये परे हो हन्देर् इति सूत्रमस्ति किं सूत्रम् उच्चारणं कठिनमस्ति हो हन्देर् इति सूत्रम् एकवारं द्रष्टुं शक्नुवन्ति तत्र हो हन्तेर् इति सूत्रेण हकारस्य स्थाने किं भवति खकारादेशः भवति खकारः आदेशः भवति तर्हि भ्रूणहन् इति भ्रूणघन् इति भवति भ्रूणहन् भ्रूणघन् भवति हो हन्तेर् 7454 सूत्रसंख्या 7454 सूत्रसंख्या हो हन्तेर् इति हकारस्य हन्तेः हकारस्य नित् नित् इति परे खकारादेशः भवति तत्र तर्हि इदानीं भ्रूणघन् अभवत् भ्रूणघन् सूत्रार्थं होहन्ते ञणिनेषु अभवत् वा कुत्रचित् पठि आगतं स्यात् भवतां पठने हलन्तपुल्लिङ्गप्रकरणे हलन्तपुल्लिङ्गप्रकरणे सत्यं
तर्हि तर्हि भ्रूण अदानी आकारस्य लोपः अनेन सूत्रेण आकारस्य लोपः अन इत्यस्य आकारस्य लोपः तर्हि किं भवति भ्रौणघ्न इति भवति भ्रौणघ्न भ्रौणघ्न इति रूपं भवति भ्रौणघ्न इति रूपं भवति